कृष्णा तुमको भी थोड़ा सा माखन देगा, लोगे? ये नटखट माखन चला रहा था, मैंने इसे मना किया और इससे माखन वापस ले ला। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। नियतं कुरु कर्म त्वं कर्मज्ञायोऽद्य कर्मणः शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः। एकं शास्त्रं देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव एको मन्त्रस्तस्य नामानि